निर्मलगङ्गाय नमः ॐ निर्मलात्मकाय नमः ॐ निर्ममाय नमः ॐ निरहङ्काराय नमः ॐ विश्ववन्द्यपदाम्बुजाय नमः ॐ तत्त्वप्रधानाय नमः ॐ तद्भावाय नमः ॐ संख्यातीतगुणोज्ज्वलाय नमः ॐ अनघाय नमः ॐ सारहृदयाय नमः ॐ सुधिये नमः ॐ सारस्वतप्रदाय नमः ॐ सत्यात्मने नमः ॐ पुण्यशीलाय नमः ॐ साङ्ख्ययोगविचक्षणाय नमः ॐ तपोराशये नमः ॐ महातेजसे नमः ॐ गुणत्रयविभागविदे नमः ॐ कलिघ्नाय नमः ॐ कालकर्मज्ञाय नमः ॐ भारतेजत्रे नमः ॐ शारदाह्वानपण्डिताय नमः ॐ धर्माधर्मविभक्नाय नमः ॐ लक्ष्यभेदप्रदर्शकाय नमः ॐ नादबिन्दुकलाभिज्ञाय नमः ॐ योगिषत्पद्मभास्कराय नमः ॐ नित्यानित्यविवेकवते नमः ॐ चिदानन्दाय नमः ॐ चिन्मयात्मने नमः ॐ परकायप्रवेशकृते नमः ॐ मानसचरित्राढ्याय नमः ॐ क्षेमदायिने नमः ॐ क्षमाकराय नमः ॐ भव्याय नमः ॐ भद्रप्रदाय नमः ॐ भोजमहिन्मे नमः ॐ सुप्रकाशाय नमः ॐ तदाधाराय नमः ॐ विश्वबन्धवे नमः ॐ शुभोदयाय नमः ॐ विशालकीर्तये नमः ॐ वागीशाय नमः ॐ काञ्च्यां श्रीचक्राजाख्यन्त्रस्थापनदीक्षिताय नमः ॐ श्रीचक्रात्मकदाटाङ्कदोषदाम्बामनोरथाय नमः ॐ श्रीब्रह्मसूत्रोपनिषद्भाष्यादिग्रन्थकल्पकाय नमः ॐ चतुर्दिक्षुचित्राम्नाय प्रतिष्ठाप्त्रे नमः ॐ महामतये नमः ॐ सप्तदिनमोच्छेत्रे नमः ॐ सर्वदिग्विजयप्रभवे नमः ॐ भस्मोद्दोलितविग्रहाय नमः ॐ ज्ञानात्मकैकदन्ताढ्याय नमः ॐ कमण्डलसत्कराय नमः ॐ गुरुभूमण्डलाचार्याय नमः ॐ भगवत्पादयज्ञकाय नमः ॐ ऋष्यशृङ्गपरेश्वराय नमः ॐ सौन्दर्यलहरे मुख्यबहुस्तोत्रविधायकाय नमः ॐ चतुष्षष्टिकलाभिज्ञाय नमः ॐ ब्रह्मराक्षसमोक्षदाय नमः ॐ श्रीमण्डलमिश्रा ॐ तोटकाचार्यसम्पूज्याय नमः ॐ पद्मपादार्चिताङ्घ्रिकाय नमः ॐ हस्तामलकयोगीन्द्रब्रह्मज्ञानप्रदायकाय नमः ॐ सुरेश्वराख्यसत्युच्चसन्न्यासाश्रमदायकाय नमः ॐ नृसिंहभक्ताय नमः ॐ तद्रत्नहेरम्भपूजकाय नमः ॐ व्याख्यानसिंहासनाधीशाय नमः ॐ जगत्पूज्याय नमः त्वा गणपतिं गणपतिकं हवामहे गणपतिमिति गणपतिं हवामहे कविं कविं कवीनामुपमश्रवस्तममित्युपमश्रवः तमं ज्येष्ठराजं ज्येष्ठराजमिति ज्येष्ठा राजं ब्रह्मणः ब्रह्मणस्पते पत आनः न शृण्वन्नोतिभिः ऊतिभिः सीदा ऊतिभिरच्युति साधनमिति साधनं प्रणः नो देवी सरस्वती वाचेभिर्वाचिनीपति वाजिनीपतेति वाजिनीपति धेनमभित्री अवत्पित्यवतु वाक्तेऽप्यै नमः नमस्ते ते रुद्रमन्यवे मन्यव उतो ते उतो इत्युतो त इषवे नमः नम इति नमः नमस्ते ते अस्तु धन्वने बाहुभ्यामुता बाहुभ्यामिति बाहुभ्याम् उत ते
ते नमः नम इति नमः जाते इषुः शिवतमा शिवतमा शिवं शिवतमेति शिवा तमा शिवं बभूव बभूवते ते धनुः धनुरिति धनुः शिवा शरव्या शरव्याय या तव तपतया तया नः नो रुद्रा रुद्रमृडया मृडयेति मृडया या ते रुद्रा रुद्रशिवा शिवा तनोः तनोरघोरा अघोरा पापकाशिनी अपापकाशिनीत्यपापकाशिनी तया नः नस्तनुवा तनुवा शन्तमया शन्तमया गिरिशन्ता शन्तमयेति शन्तमया गिरिशन्ताभि गिरिशन्तेति गिरिशन्ता अभिचाकशीः चाकशीहीति चाकशीः यामिषुम् इषुम् गिरिशन्ता गिरिशन्तहस्ते गिरिशन्तेति गिरिशन्ता हस्ते बिभर्षि बिभर्ष्यस्तवे अस्तव इत्यस्तवे शिवाम् गिरित्रा गिरित्रताम् गिरित्रेति गिरित्रा ताम् कुरु कुरु माहि गुंसेः विगुंसेः पुरुषम् पुरुषम् जगत् जगदिति जगत् शिवेन वचसा वचसा त्वा गिरिशा गिरिशाच्छा अच्छा वदामते वदामतेति वदामसे यथा नः सर्वम् सर्वमित् जगत् जगदजक्ष्मम् अजक्ष्मकम् सुमनाः सुमना असत् सुमना इति सुमनाः तदित्यसत् अध्यवोचत् अवोचदधिवक्ता अधिवक्ता प्रथमः अधिवक्तेत्यधिवक्ता प्रथमो देव्यः देव्योऽभिषक् भिषगिति भिषक् अहेकश्च सर्वान् सर्वान् जम्भयन् जम्भयन् सर्वाः सर्वाश्च तयातु धान्यः यातु धान्य इति यातु धान्यः असौ यः यस्ताम्रः ताम्रो अरुणः अरुण उत बभ्रुः बभ्रः सुमङ्गलः सुमङ्गल इति सुमङ्गलः ये च ते इमागुं रुद्रा रुद्रा अभितः अभितो दिक्षु दिक्षु श्रिताः श्रिताः सहस्रशः सहस्रशो वा अवैषाम् एषा कुम्भेडः हेड ईमहे ईमः इतीमहे असौ यः चोपतर्पति अवतर्पति नीनक्रेवः अवतर्पतेत्यवतर्पति नीनक्रेवो विलोहितः नीनक्रेव इति नीनग्रीवः विलोहित इति विलोहितः उतैनम् एनं गोपाः गोपा अदृशन् गोपा इति गोपाः अदृशन्नदृशन् अदृशन्नुदाहार्यः उदाहार्य इत्युदाहार्यः उतैनम् एनं विश्वा विश्वा भूतानि भूतानि सह सदृष्टः दृष्टो मृडयाति मृडयाति नः न इति नः नमो अस्तु अस्तु नीनक्रेवाय नीनक्रेवाय सहस्राक्षाय नीनक्रेवायेति नीनग्रीवाय सहस्राक्षाय मेढुचे सहस्राक्षायेति सहस्रा अक्षाय मेढुष इति मेढुषे अधो ये अधो इत्यधो ये अस्य तत्त्वानः सत्त्वानोऽहम् अहं तेभ्यः तेभ्यो करम् अकरम् नमः नम इति नमः
प्रमुञ्च मुञ्च धन्वनः धन्वनस्त्वं उभयोरार्त्नियो ज्यामिति ज्याम् हस्त इचवः पराताः ता भगवः भगवो वपा भगव इति भगवः वपेति वपा अपतत्यधनुः अपतत्येत्यवतत्या धनुस्त्वं त्वकं सहस्राक्षशते शुधे सहस्राक्षेति सहस्राक्ष शते शुध इति शता इषुधे निशीर्य चल्यानाम् निशीर्येदिनि शीर्या शल्यानां मुखा शिवो नः सुमना भव सुमना इति सुमना भवेति भव विज्यं धनुः विज्यमिति वीज्यम् धनुः कपर्दिनः कपर्दिनो विशल्यः विशल्यो बाणवान् विशल्य इति विशल्यः बाणवान् उत बाणवानिति बाणवान् उतेत्युत अनेशन्नस्य अस्येषवः इषव आभुः आभुरस्य अस्य निसङ्गतिः निसङ्गतिरिति निसङ्गतिः याते ते हेतिः हेतुर्मेढुष्टमा मेढुष्टमहस्ते मेढुष्टमेत मेढोत्तमा हस्ते बभूवते ते धनुः धनुरिति धनुः अस्मान् विश्वतः विश्वतस्त्वं त्वमयक्ष्मया अयक्ष्मया परिभुज भुजेति भुज नमस्ते ते अस्त्वायुधाय आयुधाय अनादताय धृष्णवे अनादतायेत्यनादताय धृष्णव इति धृष्णवे उभाभ्यामुत उत ते नमः नमो बाहुभ्यां तव बाहुभ्यामिति बाहुभ्यां तव धन्वने धन्वन इति धन्वने परिते ते धन्वनः धन्वनो हेतिः हेतिरस्मान् वृणक्तो विश्वतः विश्वत इति विश्वतः अथो यः अथो इत्यथो य इषुधिः इषुधिस्तव इषुधिरिषुधिः तवारे आरे अस्मन्नि निधेहि देहितं तमिलितं नमो हिरण्यबाहवे सेनान्ये हिरण्यबाहव इति हिरण्यबाहवे सेनान्ये दिशां सेनान्य इति सेनान्ये दिशाञ्च पतये नमः नमो नमः नमो वृक्षेभ्यः हरिकेशेभ्यः पशूनाम् हरिकेशेभ्य इति हरिकेशेभ्यः पशूनां पतये नमः नमो नमः नमः सत्पिञ्जराय त्विषीमते पथीनां त्विषीमत इति त्विषीमते पथीनां पतये नमः नमो नमः नमो बभ्यषाय विव्याधिने नानां विव्याधिन इति विव्याधिने अन्नानां पतये नमः नमो नमः नमो हरिकेशायोपवीदिने हरिकेशायेति हरिकेशाय उपवेदिने पुष्टानाम्
उपवीतिनैत्युपवीतिने पुष्टानां पतये पतये नमः नमो नमः नमो भवस्य भवत्य हेत्यै हेत्यै जगतां पतये पतये नमः नमो नमः नमो रुद्राय रुद्राय ददामिने आददामिने क्षेत्राणाम् आददामिनैत्या ददामिने क्षेत्राणां पतये पतये नमः नमो नमः नमः सूताय सूताय अहन्त्याय वनानां पतये पतये नमः नमो नमः नमो रोहिताय रोहिताय स्थपतये स्थपतये वृक्षाणां पतये पतये नमः नमो नमः नमो मन्त्रिणे मन्त्रिणे वाणिजाय वाणिजाय कक्षाणां पतये पतये नमः नमो नमः नमो भुवन्तये भुवन्तये वारिवस्कृताय वारिवस्कृताय औषधीनां वारिवस्कृतायेति वारिवः कृताय औषधीनां पतये पतये नमः नमो नमः नम उच्चैर्घोषाय उच्चैर्घोषाय क्रन्दयते उच्चैर्घोषायेत्युच्चैः घोषाय आक्रन्दयते पत्तीनाम् आक्रन्दयत इत्याक्रन्दयते पत्तीनां पतये पतये नमः नमो नमः नमः कृत्स्नवीताय कृत्स्नवीताय धावते कृत्स्नवीतायेति कृत्स्नवीताय धावते तत्त्वनां पतये पतये नमः नम इति नमः नमः सहमानाय निव्याधिने निव्याधिन आव्याधिनीनां व्याधिन इति निव्याधिने आव्याधिनीनां पतये आव्याधिनीनामित्याव्याधिनीनां पतये नमः नमो नमः नमः ककुभाय ककुभाय निषङ्गिणे निषङ्गिणे स्तेनानां निषङ्गिण इति निषङ्गिणे स्तेनानां पतये पतये नमः नमो नमः नमो निषङ्गिणे निषङ्गिण इषु धिमते निषङ्गिण इति निषङ्गिणे इषु धिमते तस्कराणाम् इषु धिमत इति इषु धिमते तस्कराणां पतये पतये नमः नमो नमः नमो वञ्चते वञ्चते परिवञ्चते परिवञ्चते स्थायूनां परिवञ्चत इति परिवञ्चते स्थायूनां पतये पतये नमः नमो नमः नमो निचेरवे निचेरवे परिचराय निचेरव इति निचेरवे परिचरायारण्यानां परिचरायेति परिचराय अरण्यानां पतये पतये नमः नमो नमः नमः सृकाविभ्यः सृकाविभ्यो जिगागुंसद्भ्यः सृकाविभ्य इति सृकाविभ्यः जिगागुंसद्भ्यो मुष्णदां जिगागुंसद्भ्य इति जिगागुंसद्भ्यः मुष्णदां पतये पतये नमः नमो नमः नमोऽसिमद्भ्यः असिमद्भ्यो नक्तम् असिमद्भ्य इत्यसिमतेभ्यः नक्तं चरद्भ्यः चरद्भ्यः प्रकृन्तानां चरद्भ्य इति चरद्भ्यः प्रकृन्तानां पतये प्रकृन्तानामिति प्रकृन्तानां पतये नमः नमो नमः नम उष्णेचुणे उष्णेचुणे गिरिचराय गिरिचराय कुलुञ्चानां गिरिचरायेति गिरिचराय कुलुञ्चानां पतये पतये नमः नमो नमः नम इषुकृद्भ्यः इषुकृद्भ्यो धन्वाभिभ्यः इषुमद्भ्य इति इषुमद्भ्यः धन्वाभिभ्यश्च
धन्वाविभ्य इति धन्वावेभ्यः स्वाहा वो नमः नमो नमः नम आतन्मानेभ्यः आतन्मानेभ्यः प्रतितधानेभ्यः आतन्मानेभ्य इत्यातन्मानेभ्यः प्रतितधानेभ्यश्च प्रतितधानेभ्य इति प्रतिदधानेभ्यः स्वाहा वो नमः नमो नम आदच्छद्भ्यः आदच्छद्भ्यो विदृढद्भ्यः आदच्छद्भ्य इत्यायच्छद्भ्यः विसृजद्भ्यश्च विसृजद्भ्य इति विसृजद्भ्यः चपः वो नमः नमो नमः नमोऽस्यभ्यः अस्यभ्यो विद्यद्भ्यः अस्यभ्य इत्यस्यद्भ्यः विद्यद्भ्यश्च विद्यद्भ्य इति विद्यद्भ्यः चपः वो नमः नमो नमः नम आसीनेभ्यः आसीनेभ्यः शयानेभ्यः शयानेभ्यश्च चवः वो नमः नमो नमः नमः स्वपद्भ्यः स्वपद्भ्यो जाग्रद्भ्यः स्वपद्भ्य इति स्वपद्भ्यः जाग्रद्भ्यश्च जाग्रद्भ्य इति जाग्रद्भ्यः चवः वो नमः नमो नमः नमस्तिष्ठद्भ्यः तिष्ठद्भ्यो दावद्भ्यः तिष्ठद्भ्य इति तिष्ठद्भ्यः धावद्भ्यश्च धावद्भ्य इति धावद्भ्यः चवः वो नमः नमो नमः नमः सभाभ्यः सभाभ्यः सभापतिभ्यः सभापतिभ्यश्च सभापतिभ्य इति सभापतिभ्यः चवः वो नमः नमो नमो अश्वेभ्यः अश्वेभ्यो अश्वपतिभ्यः अश्वपतिभ्यश्च अश्वपतिभ्य इत्यश्वपतिभ्यः चवः वो नमः नम इति नमः नम आव्याधिनेभ्यः आव्याधिनेभ्यो विविद्यन्तेभ्यः आव्याधिनेभ्य इत्याव्याधिनेभ्यः विविद्यन्तेभ्यश्च विविद्यन्तेभ्य इति विविद्यन्तेभ्यः चवः वो नमः नमो नमः नम उगणाभ्यः उगणाभ्यस्त्रिगुंहतेभ्यः त्रिगुंहतेभ्यश्च चवः वो नमः नमो नमः नमो गुत्सेभ्यः वृत्सेभ्यो वृत्सपतिभ्यः वत्सपतिभ्यश्च वृत्सपतिभ्य इति वृत्सपतिभ्यः चवः वो नमः नमो नमः नमो व्रतेभ्यः व्रतेभ्यो व्रातपतिभ्यः व्रातपतिभ्यश्च व्रातपतिभ्य इति व्रातपतिभ्यः चवः वो नमः नमो नमः नमो गणेभ्यः गणेभ्यो गणपतिभ्यः गणपतिभ्यश्च गणपतिभ्य इति गणपतिभ्यः चवः वो नमः नमो विरूपेभ्यः विरूपेभ्यो विश्वरूपेभ्यः विरूपेभ्य इति विरूपेभ्यः विश्वरूपेभ्यश्च विश्वरूपेभ्य इति विश्वरूपेभ्यः चवः वो नमः नमो नमः नमो महद्भ्यः महद्भ्यः क्षुल्लकेभ्यः महद्भ्य इति महद्भ्यः क्षुल्लकेभ्यश्च चवः वो नमः नमो नमः नमो रथिभ्यः रथिभ्यो रथेभ्यः रथिभ्य इति रथेभ्यः अरथेभ्यश्च चवः वो नमः नमो नमः नमो रथेभ्यः रथेभ्यो रथपतिभ्यः रथपतिभ्यश्च रथपतिभ्य इति रथपतिभ्यः चवः वो नमः नमो नमः नमः सेनाभ्यः सेनाभ्यः सेनानिभ्यश्च सेनानिभ्य इति सेनानिभ्यः चवः वो नमः नमो नमः नमः क्षत्रुभ्यः क्षत्रुभ्यः सङ्ग्रहेतृभ्यः क्षत्रुभ्य इति क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च सङ्ग्रहेतृभ्य इति सङ्ग्रहेतृभ्यः चवः वो नमः नमो नमः नमस्तक्षभ्यः कक्षभ्योऽर्थकारेभ्यः कक्षभ्य इति दक्षभ्यः रथकारेभ्यश्च रथकारेभ्य इति रथकारेभ्यः चवः वो नमः नमो नमः
कुलारेभ्यः कर्पारेभ्यः कर्पारेभ्यश्च च वः वो नमः नमो नमः नमः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यः निषादेभ्यश्च च वः वो नमः नमो नमः नम इषकृद्भ्यः इषकृद्भ्यो धन्वकृद्भ्यः इषकृद्भ्य इति इषकृतेभ्यः धन्वकृद्भ्यश्च धन्वकृद्भ्य इति धन्वकृतेभ्यः च वः वो नमः नमो नमः नमो मृगयेभ्यः मृगयेभ्यः स्वनिभ्यः मृगयेभ्य इति मृगयोभ्यः स्वनिभ्यश्च स्वनिभ्य इति स्वनिभ्यः च वः वो नमः नमो नमः नमः स्वभ्यः स्वभ्यः स्वपदेभ्यः स्वपदेभ्यश्च स्वपदेभ्य इति स्वपदेभ्यः च वः वो नमः नमो पपाय पपाय च रुद्राय रुद्राय च नमः नमः शर्वाय शर्वाय च पशुपतये पशुपतये च पशुपतये इति पशुपतये च नमः नमो नीलग्रीवाय नीलग्रीवाय च नीलग्रीवायेति नीलग्रीवाय शितिकण्ठाय शितिकण्ठाय च शितिकण्ठायेति शितिकण्ठाय च नमः नमः कपर्दिने कपर्दिने च व्युक्तकेशाय व्युक्तकेशाय च व्युक्तकेशायेति व्युक्तकेशाय च नमः नमः सहस्राक्षाय सहस्राक्षाय च सहस्राक्षायेति सहस्रा अक्षाय शतधन्वने शतधन्वने च शतधन्वन इति शतधन्वने च नमः नमो गिरिजाय गिरिजाय च चिपिविष्टाय चिपिविष्टाय च चिपिविष्टायेति चिपिविष्टाय च नमः नमो मेढुट्टमाय मेढुट्टमाय च मेढुट्टमायेति मेढुत्तमाय चेषुमते इषुमते च इषुमत इति इषुमते च नमः नमो रत्वाय रत्वाय च वामनाय वामनाय च नमः नमो बृहते बृहते च पर्षीयसे पर्षीयसे च नमः नमो वृद्धाय च संवृद्धने संवृद्धने च संवृद्धन इति संवृद्धने च नमः नमो अग्र्याय अग्र्याय च प्रथमाय प्रथमाय च नमः नम आशवे आशवे च ताजराय जिराय च नमः नमः शीघ्रियाय शीघ्रियाय च शेभ्याय शेभ्याय च नमः नम ऊर्म्याय ऊर्म्याय चावस्वन्याय अवस्वन्याय च अवस्वन्यायेत्यवस्वन्याय च नमः नमः स्रोतस्याय स्रोतस्याय च द्वीप्याय वेप्याय च चेति च नमो ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय कनिष्ठाय च नमः नमः पूर्वजाय पूर्वजाय च पूर्वजायेति पूर्वजाय च परजाय अपरजाय च अपरजायेत्य पराजाय च नमः नमो मध्यमाय मध्यमाय च अपगल्भाय अपगल्भाय च अपगल्भायेत्यपगल्भाय च नमः नमो जघन्याय जघन्याय च बुद्ध्याय बुद्ध्याय च नमः नमः सोऽभ्याय सोऽभ्याय च प्रतिसर्याय प्रतिसर्याय च प्रतिसर्यायेति प्रतिसर्याय च नमः नमो याम्याय याम्याय च क्षेम्याय क्षेम्याय च नमः नम उर्वर्याय उर्वर्याय च खल्याय खल्याय च नमः नमः श्लोक्याय श्लोक्याय चावसान्याय अवसान्याय च अवसान्यायेत्यवसान्याय च नमः नमो वन्याय वन्याय च कक्ष्याय कक्ष्याय च नमः नमः श्रपाय श्रपाय च प्रतिश्रवाय प्रतिश्रवाय च प्रतिश्रवाय प्रतिश्रवाय च
च नमः नम आशुषेणाय आशुषेणाय च आशुषेणायेत्याशु सेनाय चाशुरथाय आशुरथाय च आशुरथायेत्याशुरथाय च नमः नमः शूराय शूराय च चापभिन्दते अपभिन्दते च अपभिन्दत इत्यव भिन्दते नमो वर्मिणे वर्मिणे च परोधने परोधने च नमः नमो विल्मिने विल्मिने च कवचिने कवचिने च नमः नमः श्रुताय श्रुताय च श्रुतसेनाय श्रुतसेनाय च श्रुतसेनायेति श्रुतसेनाय चेति च नमो दुन्दुभ्याय दुन्दुभ्याय च आहनन्याय आहनन्याय च आहनन्यायेत्या आहनन्याय च नमः नमो धृष्णवे धृष्णवे च प्रमृषाय प्रमृषाय च प्रमृषायेति प्रमृषाय च नमः नमो दूताय दूताय च प्रहिताय प्रहिताय च प्रहितायेति प्रहिताय च नमः नमो निषङ्गिणे निषङ्गिणे च निषङ्गिण इति निसङ्गिने चेषु धिमते शुधिमते च शुधिमत इति शुधिमते च नमः नमस्तीक्ष्णेशवे तीक्ष्णेशवे च तीक्ष्णेशव इति तीक्ष्णशवे चायुधिने आयुधिने च नमः नमः स्वायुधाय स्वायुधाय च स्वायुधायेति सुयुधाय सुधन्वने सुधन्वने च सुधन्वन इति सुधन्वने च नमः नमः श्रुत्याय श्रुत्याय च पथ्याय पथ्याय च काट्याय च नीप्याय नीप्याय च नमः नमः सूत्याय सूत्याय च सरस्याय सरस्याय च नमः नमो नाद्याय नाद्याय च वैशन्ताय वैशन्ताय च नमः ओप्याय च अपट्याय अपट्याय च नमः नमो वर्ष्याय वर्ष्याय च वर्ष्याय अवर्ष्याय च नमः नमो मेघ्याय मेघ्याय च विद्युत्याय विद्युत्याय च विद्युत्यायेति विद्युत्याय नमः नम एत्रियाय एत्रियाय च तप्याय आतप्याय च आतप्यायेत्या तप्याय नमः नमो वात्याय वात्याय च रेष्म्याय रेष्म्याय च नमः नमो वास्तप्याय वास्तप्याय च वास्तुपाय वास्तुपाय च वास्तुपायेति वास्तुपाय चेति च नमः सोमाय सोमाय च रुद्राय रुद्राय च नमः नमः ताम्राय ताम्राय चारुणाय अरुणाय च नमः नमः संगाय संगाय च पशुपतये पशुपतये च पशुपतय इति पशुपतये च नमः नम उग्राय उग्राय च भीमाय भीमाय च नमः नमो अग्रे वधाय अग्रे वधाय च अग्रे वधायेत्यग्रे वधाय च दूरे वधाय दूरे वधाय च दूरे वधायेति दूरे वधाय च नमः नमो हन्त्रे हन्त्रे च हनीयसे हनीयसे च नमः नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यो नमः हरिकेशेभ्य इति हरिकेशेभ्यः नमः ताराय ताराय नमः नमः शम्भवे शम्भवे च शम्भव इति शम्भवे च मयो भवे मयो भवे च मयो भव इति मयः भवे च नमः नमः शङ्कराय शङ्कराय च शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्करायेति मयः कराय च नमः नमः शिवाय
शिवाय च शिवतराय शिवतराय च शिवतरायेति शिवाप्तराय च नमः नमस्तीर्थ्याय तीर्थ्याय च कूल्याय कूल्याय च नमः नमः पार्याय पार्याय च वार्याय वार्याय च नमः नमः प्रतरणाय प्रतरणाय च प्रतरणायेति प्रातरणाय चोत्तरणाय उत्तरणाय च उत्तरणायेत्युतोत्तरणाय च नमः आधार्याय च आधार्यायेत्यार्याय आलाद्याय आलाद्याय च आलाद्यायेत्यालाद्याय च नमः नमः षष्प्याय षष्प्याय च फेन्याय फेन्याय च नमः नमः सिगत्याय सिगत्याय च प्रवाह्याय प्रवाह्याय च प्रवाह्यायेति प्रवाह्याय चेति च नमः इरण्याय इरण्याय च प्रपथ्याय प्रपथ्याय च प्रपथ्यायेति प्रपथ्याय च नमः नमः किगुंशिलाय किगुंशिलाय च क्षयनाय क्षयनाय च नमः नमः कपर्दिने कपर्दिने च पुलस्तये पुलस्तये च नमः नमो गोष्ठ्याय गोष्ठ्याय च गोष्ठ्यायेति गोष्ठ्याय गृह्याय गृह्याय च नमः नमस्तल्प्याय तल्प्याय च गेह्याय गेह्याय च नमः नमः काट्याय काट्याय च गह्वरेष्ठाय गह्वरेष्ठाय च गह्वरेष्ठायेति गह्वरेष्ठाय नमः नमो हृदयाय हृदयाय च तन्वेष्प्याय वेष्प्याय च निवेष्प्यायेति निवेष्प्याय च नमः नमः पाकुंसव्याय पाकुंसव्याय च रडस्याय रडस्याय च नमः नमः शुष्ट्याय शुष्ट्याय च हरित्याय हरित्याय च नमः नमो लोप्याय लोप्याय च लोलप्याय उलप्याय च नमः नमः ऊर्व्याय ऊर्व्याय च सूर्म्याय सूर्म्याय च नमः नमः पन्याय पन्याय च पर्णशद्याय पर्णशद्याय च पर्णशद्यायेति पर्णशद्याय च नमः नमोपगुरमाणाय अपगुरमाणाय च अपगुरमाणायेत्यपगुरमाणाय चाभिघ्नते अभिघ्नते च अभिघ्नत इत्यभिघ्नते च नमः नमाख्युदते आख्युदते च आख्युदत इत्याख्युदते च प्रख्युदते प्रख्युदते च प्रख्युदत इति प्रख्युदते च नमः नमो वः गिरिकेभ्यः गिरिकेभ्यो देवानां हृदयेभ्यः हृदयेभ्यो नमः नमो विक्षीणकेभ्यः विक्षीणकेभ्यो नमः विक्षीणकेभ्य इति विक्षीणकेभ्यः नमो विचिन्वत्येभ्यः विचिन्वत्येभ्यो नमः विचिन्वत्येभ्य इति विचिन्वत्येभ्यः नमः आनिर्हतेभ्यः आनिर्हतेभ्यो नमः आनिर्हतेभ्य इत्यानिर्हतेभ्यः नमः आमेवत्केभ्यः आमेवत्केभ्य इत्यामेवत्के द्रावे अन्धसः अन्धसत्पदे पदे दरिद्रद दरिद्रन्नीललोहित नीललोहितेति नीललोहित येषां पुरुषाणां पुरुषाणामेषाम् येषां पशूनां मा भेः भेन्मा मारः रोमो मो एषां मो इति मो येषां किं किञ्चन च नाममत आममदित्याममत जाते ते रुद्र रुद्रशिवा शिवा तनो विश्वाह भेषजी विश्वाह भेषजीति विश्वाह भेषजी शिवा रुद्रस्य भेषजी भेषजी तया नः
नो मृडा मृडजीवसे जीवस इति जीवसे इमागुं रुद्राय तपसे तपसे कपर्दिने क्षयद्वीराय क्षयद्वीरायेति क्षयत् वीराय भरामहे मदिमिति मदिं यथा नः नश्यं शमसत् असद्विपदे विपदे चतुष्पदे विपद इति द्विपदे चतुष्पदे विश्वं चतुष्पद इति चतुःपदे विश्वं पुष्टं ग्रामे अनातुरमित्यनातुरम् विडानः नो रुद्रोत उदनः नो मयः क्षयद्वीराय नमसा क्षेद्वीरायेति क्षयद् वीराय नमसा विधेमते त इति ते यच्छं योश्च च मनुराजते आयजे पिता आयज इत्यायजे पिता तदश्याम अश्याम तव रुद्रप्रणीतौ प्रणीता विधिप्राणीतौ मानः नो महान्तमुता उतमा मानः नो अर्भकं मानः उक्षन्तमुत उतमा मानः न उक्षिदमित्युक्षिदं मानः नो वधेः पितरं मोता उत मातरं प्रिया मानः नस्तनुवः तनुवो रुद्ररेरिषः रीरिष इति रीरिषः मानः नस्तोके तनये मानः न आयुषि मानः नो गोषुमा मानः नो अश्वेषु रीरिषः रीरिष इति रीरिषः वीरान्मा मानः नो रुद्रभामितः भामितो वधेरविष्मन्तः अविष्मन्तो नमसा विधेमते त इति ते आराते ते गोघ्न उत गोघ्न इति गोघ्ने उत पूरुषघ्ने क्षयद्वीराय पूरुषघ्न इति पूरुषाग्ने क्षयद्वीरायेति क्षयत् वीराय अस्मे ते अस्मे इत्यस्मे ते अस्मित्यस्तु रक्षा च नः नो अधि च देव ब्रोह्यथा अथा च नः न शर्म यच्छद्विबर्हाः इति द्विबर्हाः स्तुः श्रुतं गर्तसदं गर्तसदमिति गर्तसदं युवानं मृगन्न भीममुपहत्नुमुग्रमित्युग्रं रुडाचरित्रे रुद्रस्तबानः तबानो अन्यन्ते ते अस्मन्ने निवपन्तु सेनाः सेना इति सेनाः परिणः नो रुद्रस्य हेतिः हेतिर्वृणक्तु परिद्वेषस्य दुर्मतिरघायोः दुर्मतिरिति दुःमतिः अघायोरित्यघायोः अवस्थिरा मघवद्भ्यस्तनुष्व मघवद्भ्य इति मघवद्भ्यः तोकाय तनयाय मृडयेत मृडया मेढट्टमशिवतम मेढट्टमेति मेढो तम शिवतम शिवतमेति शिवतम शिवो नः सुमनाः
सुमना भव सुमना इति सुमनाः भवेति भव परमे वृक्षे वृक्ष आयुधम् आयुधं निधाय निधाय कृत्तिं निधायेति निधाय कृत्तिं वसानः वसान आचर चन पिनाकं पिनाकं बिभ्रत बिभ्रदा आगहे कहेति कहे विकिरित विलोहित विकिरितेति विकिरित विलोहित नमः विलोहितेति विलोहित नमस्ते ते अस्तु अस्तु भगवः भगव इति भगवः नमः ओम निस्संगाय नमः ओम निर्मलात्मकाय नमः ओम निर्ममाय नमः ओम निरहंकाराय नमः ओम विश्ववन्द्यपदाम्बुजाय नमः ओम तत्त्वप्रधानाय नमः ओम तद्भावाय नमः ओम संख्यातीतगुणोज्ज्वलाय नमः ओम अनघाय नमः ओम सारहृदयाय नमः ओम सुधिये नमः ओम सारस्वतप्रदाय नमः ओम सत्यात्मने नमः ओम पुण्यशीलाय नमः ओम सांख्ययोगविचक्षणाय नमः ओम तपोराशये नमः ओम महातेजसे नमः ओम गुणत्रयविभागविदे नमः ओम कलिघ्नाय नमः ओम कालकर्मज्ञाय नमः ओम भारतेजत्रे नमः ओम शारदाह्वानपण्डिताय नमः ओम धर्माधर्मविभक्नाय नमः ओम लक्ष्यभेदप्रदर्शकाय नमः ओम नादबिन्दुकलाभिज्ञाय नमः ओम योगिषत्पद्मभास्कराय नमः ओम नित्यानित्यविवेकवते नमः ओम चिदानन्दाय नमः ओम चिन्मयात्मने नमः ओम परकाय प्रवेशकृते नमः ओम मानुषचरित्राढ्याय नमः ओम क्षेमदायिने नमः ओम क्षमाकराय नमः ओम भव्याय नमः ओम भद्रप्रदाय नमः ओम भोजमहिन्मे नमः ओम सुप्रकाशाय नमः ओम तदाधाराय नमः ओम विश्वबन्धवे नमः ओम शुभोदयाय नमः ओम विशालकीर्तये नमः ओम वागीशाय नमः ओम कांच्यां श्रीचक्राजाख्यन्त्रस्थापनदीक्षिताय नमः ओम श्रीचक्रात्मकदाटाङ्कदोषदाम्बा मनोरथाय नमः ओम श्री ब्रह्मसूत्रोपनिषद्वाक्यादिग्रन्थकल्पकाय नमः ओम चतुर्दिक्षुचित्राम्नाय प्रतिष्ठाप्त्रे नमः ओम महामतये नमः ओम सप्तदिनमोच्छेत्रे नमः ओम सर्वदिग्विजयप्रभवे नमः ओम भस्मोद्दोलितविग्रहाय नमः ओम ज्ञानात्मकैकदन्ताढ्याय नमः ओम कमण्डलसत्कराय नमः ओम गुरुभूमण्डलाचार्याय नमः ओम भगवत्पादयज्ञकाय नमः ओम ऋष्यशृङ्गपरेश्वराय नमः ओम सौन्दर्यलहरे मुख्यबहुस्तोत्रविधायकाय नमः ओम चतुष्षष्टिकलाभिज्ञाय नमः ओम ब्रह्मराक्षसमोक्षदाय नमः ओम श्रीमण्डलमिश्रा ओम तोटकाचार्यसम्पूज्याय नमः ओम पद्मपादार्जिताङ्घ्रिकाय नमः ओम हस्तामलकयोगीन्द्रब्रह्मज्ञानप्रदायकाय नमः ओम सुरेशराक्षसत्युत्सन्न्यासाश्रमदायकाय नमः ओम नृसिंहभक्ताय नमः ओम तद्रत्नहेरम्भपूजकाय नमः ओम व्याख्यानसिंहासनाधीशाय नमः ओम जगत्पूज्याय नमः त्वा गणपतिं गणपतिकं हवामहे गणपतिमिति गणपतिं हवामहे कविं कविं कवीनां कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमं ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजमिति ज्येष्ठा राजं ब्रह्मणां ब्रह्मणः ब्रह्मणस्पते पत आनः न शृण्वन्नोतिभिः ऊतिभिः सीदा ऊतिभिरच्युति सीदसादनं साधनमिति साधनं प्रणः नो देवी देवी सरस्वती सरस्वती पातेभिः
वाजेभिर्वाजिनीपति वाजिनीपतेति वाजिनीपतिः धेनमभित्री अवत्पित्यवतु वाक्तेऽप्यै नमः नमस्ते ते रुद्रा रुद्रमन्यवे मन्यव उतो ते उतो इत्युतो त इषवे नमः नम इति नमः नमस्ते ते अस्तु धन्वने बाहुभ्यामुता बाहुभ्यामिति बाहुभ्याम् उत ते नमः नम इति नमः जाते इषुः शिवतमा शिवतमेति शिवतमा शिवं बभूवते ते धनुरिति धनुः शिवा शरव्याय यादव तपतया तया नः नो रुद्रमृडयेति मृडया याते ते रुद्रशिवा शिवा तनूरघोरा अघोरा पापकाशिनी अपापकाशिनीत्यपापकाशिनी तया नः नस्तनुवा शन्तमया गिरिशन्तमयेति शन्तमया गिरिशन्तेति गिरिशन्ता अभिचाकशीः चाकशीहेति चाकशीः यामिषुं गिरिशन्तहस्ते गिरिशन्तेति गिरिशन्ता हस्ते बिभर्ष्यस्तवे अस्तव इत्यस्तवे शिवां गिरित्रेति गिरित्रा तां कुरु माहि विगुंसेः पुरुषं जगदिति जगत् शिवेन वचसा त्वा गिरिशाच्छा अच्छा वदामतेति यथा नः सर्वमित् जगदजक्ष्मम् अजक्ष्मकं सुमना असद सुमना इति सुमनाः तदित्यसद अवोचदधिवक्ता प्रथमः अधिवक्तेत्यधिवक्ता प्रथमो देव्योऽभिषगिति भिषक् अहेकश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्य इति यातु धान्यः असौ यस्ताम्रः ताम्रो अरुण उत बभ्रुः सुमङ्गलः सुमङ्गल इति सुमङ्गलः ये च इमागुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशः सहस्रशो वा अवैषाम् एषा कुम्भेडः हेड ईमः इतीमहे असौ यः अवतर्पति नेन क्रेवः अवतर्पतेत्यवतर्पते नेन क्रेवो विलोहितः नेन क्रेव इति नेन ग्रीवः विलोहित इति विलोहितः उतैनम् एनं गोपा अदृशन् गोपा इति गोपाः उदाहार्य इत्युदाहार्यः उदैनम् एनं विश्वा भूतानि
भूतानि सह स दृष्टः दृष्टो मृडयाति मृडयाति नः न इति नः नमो अस्तु नीनक्रेवाय नीनक्रेवाय सहस्राक्षाय नीनग्रीवायेति नीलग्रीवाय सहस्राक्षाय मेढुचे सहस्राक्षायेति सहस्र अक्षाय मेढुष इति मेढुषे अधो ये अस्य तत्त्वानः सत्त्वानोऽहम् अहं तेभ्यो करम् अकरन् नमः नम इति नमः प्रमुञ्च उभयोरार्त्न्यो ज्यामिति ज्याम् हस्त इषवः पराताः ता भगवः भगव इति भगवः वपेति वपा अपतत्यधनुः अपतत्येत्यवतत्या धनुस्त्वम् त्वकं सहस्राक्ष सहस्राक्षशतेषुधे सहस्राक्षेति सहस्राक्ष शतेषुध इति शत इषुधे निशीर्य चल्यानाम् निशीर्येति शीर्या शल्यानाम् मुखा शिवः शिवो नः सुमना भव सुमना इति सुमना भवेति भव विज्यम् धनुः विज्यमिति वीज्यम् धनुः कपर्दिनः कपर्दिनो विशल्यः विशल्यो बाणवान् विशल्य इति विशल्यः बाणवान् उत बाणवानिति बाणवान् उतेत्युत अनेशन्नस्य अस्येषवः इषव आभुः आभुरस्य अस्य निसङ्गतिः निसङ्गतिरिति निसङ्गतिः याते ते हेतिः हेतिर्मेढुष्टमा मेढुष्टमहस्ते मेढुष्टमेति मेढोत्तमा हस्ते बभूव बभूवते ते धनुः धनुरिति धनुः तयास्मान् अस्मान् विश्वतः विश्वतस्त्वम् त्वमयक्ष्मया अयक्ष्मया परे परिभुज भुजेति भुज नमस्ते ते अस्तु अस्त्वायुधाय आयुधाय अनादताय अनादताय धृष्णवे अनादतायेत्यनादताय धृष्णव इति धृष्णवे उभाभ्यामुत उदते ते नमः नमो बाहुभ्याम् बाहुभ्याम् तव बाहुभ्यामिति बाहुभ्याम् तव धन्वने धन्वन इति धन्वने परिते ते धन्वनः धन्वनो हेतिः हेतिरस्मान् अस्मान् वृणक्तो वृणक्तो विश्वतः विश्वत इति विश्वतः अथो यः अथो इत्यथो य इषुधिः इषुधिस्तव इषुधिरिषुधिः तवारे आरे अस्मत् अस्मन्नि निधेहि देहितं तमिलितं नमो हिरण्यबाहवे हिरण्यबाहवे सेनान्ये हिरण्यबाहव इति हिरण्यबाहवे सेनान्ये दिशाम् सेनान्य इति सेनान्ये दिशाञ्च पतये पतये नमः नमो नमः नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यः पशूनाम् हरिकेशेभ्य इति हरिकेशेभ्यः पशूनाम् पतये
पतये नमः नमो नमः नमः सत्पिञ्जराय सत्पिञ्जराय त्विषीमते त्विषीमते पथीनां त्विषीमत इति त्विषीमते पथीनां पतये पतये नमः नमो नमः नमो बभ्रशाय बभ्रशाय विव्याधिने विव्याधिने अन्नानां विव्याधिन इति विव्याधिने अन्नानां पतये पतये नमः नमो नमः नमो हरिकेशाय हरिकेशायोपवीतिने हरिकेशायेति हरिकेशाय उपवीतिने पुष्टानाम् उपवीतिन इत्युपवीतिने पुष्टानां पतये पतये नमः नमो नमः नमो भवस्य भवत्य हेत्यै हेत्यै जगतां जगतां पतये पतये नमः नमो नमः नमो रुद्राय रुद्राय ददामिने आददामिने क्षेत्राणाम् आददामिने ददामिने क्षेत्राणां पतये पतये नमः नमो नमः नमः सूताय सूताय अहन्त्याय अहन्त्याय वनानां वनानां पतये पतये नमः नमो नमः नमो रोहिताय रोहिताय स्थपतये स्थपतये वृक्षाणां वृक्षाणां पतये पतये नमः नमो नमः नमो मन्त्रिणे मन्त्रिणे वाणिजाय वाणिजाय कक्षाणां पतये पतये नमः नमो नमः नमो भुवन्तये भुवन्तये वारिवस्कृताय वारिवस्कृताय औषधीनां वारिवस्कृतायेति वारिवः कृताय औषधीनां पतये पतये नमः नमो नमः नम उच्चैर्घोषाय उच्चैर्घोषाय क्रन्दयते उच्चैर्घोषायेत्युच्चैः घोषाय आक्रन्दयते पत्तीनाम् आक्रन्दयत इत्याक्रन्दयते पत्तीनां पतये पतये नमः नमो नमः नमः कृत्स्नवीताय कृत्स्नवीताय धावते कृत्स्नवीतायेति कृत्स्नवीताय धावते तत्त्वनां तत्त्वनां पतये पतये नमः नम इति नमः नमः सहमानाय सहमानाय निव्याधिने निव्याधिन आव्याधिनीनां निव्याधिन इति निव्याधिने आव्याधिनीनां पतये आव्याधिनीनामित्याव्याधिनीनां पतये नमः नमो नमः नमः ककुबाय ककुबाय निषङ्गिणे निषङ्गिणे सेनानां निषङ्गिण इति निषङ्गिणे सेनानां पतये पतये नमः नमो नमः नमो निषङ्गिणे निषङ्गिण इति धिमते निषङ्गिण इति निषङ्गिणे इषुधिमते तस्कराणाम् इषुधिमत इति इषुधिमते तस्कराणां पतये पतये नमः नमो नमः नमो वञ्चते वञ्चते परिवञ्चते परिवञ्चते स्थायूनां परिवञ्चत इति परिवञ्चते स्थायूनां पतये पतये नमः नमो नमः नमो निचेरवे निचेरवे परिचराय निचेरव इति निचेरवे परिचरायारण्यानां परिचरायेति परिचराय अरण्यानां पतये पतये नमः नमो नमः नमः सृकाविभ्यः सृकाविभ्यो जिगागुंसद्भ्यः सृकाविभ्य इति सृकाविभ्यः जिगागुंसद्भ्यो मुष्णदां जिगागुंसद्भ्य इति जिगागुंसद्भ्यः मुष्णदां पतये पतये नमः नमो नमः
नमोऽसिमद्भ्यः असिमद्भ्यो नक्तम् असिमद्भ्य इत्यसिमतेभ्यः नक्तम् चरद्भ्यः चरद्भ्यः प्रकृन्तानां चरद्भ्य इति चरद्भ्यः प्रकृन्तानां पतये प्रकृन्तानामिति प्रकृन्तानां पतये नमः नमो नमः नम उष्णेचुणे गिरिचराय कुलुञ्चानां गिरिचरायेति गिरिचराय कुलुञ्चानां पतये पतये नमः नमो नमः नम इषुकृद्भ्यः इषुकृद्भ्यो धन्वाविभ्यः इषुमद्भ्यैदिषुमद्भ्यः धन्वाविभ्यश्च धन्वाविभ्य इति धन्वाविभ्यः तवः वो नमः नमो नमः नम आतन्मानेभ्यः आतन्मानेभ्यः प्रतितधानेभ्यः आतन्मानेभ्य इत्यातन्मानेभ्यः प्रतितधानेभ्यश्च प्रतितधानेभ्य इति प्रतिदधानेभ्यः जपः वो नमः नमो नमः नम आदच्छद्भ्यः आदच्छद्भ्यो विदृढद्भ्यः आदच्छद्भ्य इत्यायच्छद्भ्यः विसृजद्भ्यश्च विसृजद्भ्य इति विसृजद्भ्यः जपः वो नमः नमो नमः नमोऽस्यद्भ्यः अस्यद्भ्यो विद्यद्भ्यः अस्यद्भ्य इत्यस्यद्भ्यः विद्यद्भ्यश्च विद्यद्भ्य इति विद्यद्भ्यः जपः वो नमः नमो नमः नम आसीनेभ्यः आसीनेभ्यः शयानेभ्यः शयानेभ्यश्च जपः वो नमः नमो नमः नमः स्वपद्भ्यः स्वपद्भ्यो जाग्रद्भ्यः स्वपद्भ्य इति स्वपद्भ्यः जाग्रद्भ्यश्च जाग्रद्भ्य इति जाग्रद्भ्यः जपः वो नमः नमो नमः नमस्तिष्ठद्भ्यः तिष्ठद्भ्यो दावद्भ्यः तिष्ठद्भ्य इति तिष्ठद्भ्यः धावद्भ्यश्च धावद्भ्य इति धावद्भ्यः जपः वो नमः नमो नमः नमः सभाभ्यः सभाभ्यः सभापतिभ्यः सभापतिभ्यश्च सभापतिभ्य इति सभापतिभ्यः तवः वो नमः नमो नमो अश्वेभ्यः अश्वेभ्यो अश्वपतिभ्यः अश्वपतिभ्यश्च अश्वपतिभ्य इत्यश्वपतिभ्यः जपः वो नमः नम इति नमः नम आव्याधिनेभ्यः आव्याधिनेभ्यो विविद्यन्तेभ्यः आव्याधिनेभ्य इत्याव्याधिनेभ्यः विविद्यन्तेभ्यश्च विविद्यन्तेभ्य इति विविद्यन्तेभ्यः जपः वो नमः नमो नमः नम उगणाभ्यः उगणाभ्यस्त्रिगुंहतेभ्यः त्रिगुंहतेभ्यश्च जपः वो नमः नमो नमः नमो गुत्सेभ्यः गुत्सेभ्यो गुत्सपतिभ्यः गुत्सपतिभ्यश्च गुत्सपतिभ्य इति गुत्सपतिभ्यः जपः वो नमः नमो नमः नमो व्रतेभ्यः व्रतेभ्यो व्रातपतिभ्यः व्रातपतिभ्यश्च व्रातपतिभ्य इति व्रातपतिभ्यः जपः वो नमः नमो नमः नमो गणेभ्यः गणेभ्यो गणपतिभ्यः गणपतिभ्यश्च गणपतिभ्य इति गणपतिभ्यः जपः वो नमः नमो विरूपेभ्यः विरूपेभ्यो विश्वरूपेभ्यः विरूपेभ्य इति विरूपेभ्यः विश्वरूपेभ्यश्च विश्वरूपेभ्य इति विश्वरूपेभ्यः जपः वो नमः नमो नमः नमो महद्भ्यः महद्भ्यः क्षुल्लकेभ्यः महद्भ्य इति महद्भ्यः क्षुल्लकेभ्यश्च जपः वो नमः नमो नमः नमो रथिभ्यः रथिभ्यो रथेभ्यः रथिभ्य इति रथेभ्यः अरथेभ्यश्च जपः वो नमः नमो नमः नमो रथेभ्यः रथेभ्यो रथपतिभ्यः रथपतिभ्यश्च रथपतिभ्य इति रथपतिभ्यः जपः वो नमः नमो नमः
नमस्तेनाभ्यः तेनानिभ्यश्च तेनानिभ्य इति तेनानेभ्यः च वः वो नमः नमो नमः नमः क्षत्रुभ्यः क्षत्रुभ्यः सङ्ग्रहेतृभ्यः क्षत्रुभ्य इति क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च सङ्ग्रहेतृभ्य इति सङ्ग्रहेतृभ्यः च वः वो नमः नमो नमः नमस्तक्षभ्यः कक्षभ्योऽर्थकारेभ्यः कक्षभ्य इति दक्षभ्यः रथकारेभ्यश्च रथकारेभ्य इति रथकारेभ्यः च वः वो नमः नमो नमः कुलारेभ्यः कर्मारेभ्यः कर्मारेभ्यश्च च वः वो नमः नमो नमः नमः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यः निषादेभ्यश्च च वः वो नमः नमो नमः नम इषकृद्भ्यः इषकृद्भ्यो धन्वकृद्भ्यः इषकृद्भ्य इति इषकृद्भ्यः धन्वकृद्भ्यश्च धन्वकृद्भ्य इति धन्वकृद्भ्यः च वः वो नमः नमो नमः नमो मृगयुभ्यः मृगयुभ्यः श्वनिभ्यः मृगयुभ्य इति मृगयोभ्यः श्वनिभ्यश्च श्वनिभ्य इति श्वनेभ्यः च वः वो नमः नमो नमः नमः स्वभ्यः स्वभ्यः स्वपतेभ्यः स्वपतेभ्यश्च स्वपतेभ्य इति स्वपतेभ्यः च वः वो नमः नमो नमो भपाय भपाय च रुद्राय रुद्राय च नमः नमः शर्वाय शर्वाय च पशुपतये पशुपतये च पशुपतये इति पशुपतये च नमः नमो नीलग्रीवाय नीलग्रीवाय च नीलग्रीवायेति नीलग्रीवाय शितिकण्ठाय शितिकण्ठाय च शितिकण्ठायेति शितिकण्ठाय च नमः नमः कपर्दिने कपर्दिने च व्युक्तकेशाय व्युक्तकेशाय च व्युक्तकेशायेति व्युक्तकेशाय च नमः नमः सहस्राक्षाय सहस्राक्षाय च सहस्राक्षायेति सहस्रा अक्षाय शतधन्वने शतधन्वने च शतधन्वन इति शतधन्वने च नमः नमो गिरिजाय गिरिजाय च चिपिविष्टाय चिपिविष्टाय च चिपिविष्टायेति चिपिविष्टाय च नमः नमो मेढुट्टमाय मेढुट्टमाय च मेढुट्टमायेति मेढुत्तमाय चेषुमते इषुमते च इषुमत इति इषुमते च नमः नमो रत्वाय रत्वाय च वामनाय वामनाय च नमः नमो बृहते बृहते च परशीयसे परशीयसे च नमः नमो वृद्धाय च संवृद्धने संवृद्धने च संवृद्धन इति संवृद्धने नमः नमो अग्र्याय अग्र्याय च प्रथमाय प्रथमाय च नमः नम आशवे आशवे च ताजिराय जिराय च नमः नमः शीघ्र्याय शीघ्र्याय च शेभ्याय शेभ्याय च नमः नम ऊर्म्याय ऊर्म्याय च चावस्वन्याय अवस्वन्याय च अवस्वन्यायेत्यवस्वन्याय च नमः नमः स्रोतस्याय स्रोतस्याय च द्वीप्याय द्वीप्याय च चेति च नमो ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय कनिष्ठाय च नमः नमः पूर्वजाय पूर्वजाय च पूर्वजायेति पूर्वजाय च परजाय अपरजाय च अपरजायेत्य पराजाय च नमः नमो मध्यमाय मध्यमाय च अपगल्भाय अपगल्भाय च अपगल्भायेत्यपगल्भाय च नमः
नमो जघन्याय जघन्याय च बुद्धयाय बुद्धयाय च नमः नमः सोऽभ्याय सोऽभ्याय च प्रतिसर्याय प्रतिसर्याय च प्रतिसर्यायेति प्रतिसर्याय च नमः नमो याम्याय याम्याय च क्षेम्याय क्षेम्याय च नमः नमो उर्वर्याय उर्वर्याय च खल्याय खल्याय च नमः नमः श्लोक्याय श्लोक्याय च अवसान्याय अवसान्याय च अवसान्यायेत्यवसान्याय नमः नमो वन्याय वन्याय च कक्ष्याय कक्ष्याय च नमः नमः श्रपाय श्रपाय च प्रतिश्रवाय प्रतिश्रवाय च प्रतिश्रवाय प्रतिश्रवाय च नमः नमः आशुषेणाय आशुषेणाय च आशुषेणायेत्याशु सेनाय चाशुरथाय आशुरथाय च आशुरथायेत्याशुरथाय च नमः नमः शूराय शूराय च चावभिन्दते अवभिन्दते च अवभिन्दत इत्यवभिन्दते नमो वर्मिणे वर्मिणे च वरोधिने वरोधिने च नमः नमो विल्मिने विल्मिने च कवचिने कवचिने च नमः नमः श्रुताय श्रुताय च श्रुतसेनाय श्रुतसेनाय च श्रुतसेनायेति श्रुतसेनाय चेति च नमो दुन्दुभ्याय दुन्दुभ्याय च आहनन्याय आहनन्याय च आहनन्यायेत्याहनन्याय च नमः नमो धृष्णवे धृष्णवे च प्रमृषाय प्रमृषाय च प्रमृषायेति प्रमृषाय च नमः नमो दूताय दूताय च प्रहिताय प्रहिताय च प्रहितायेति प्रहिताय च नमः नमो निषङ्गिणे निषङ्गिणे च निषङ्गिण इति निसङ्गिने चेषुधिमते शुधिमते च शुधिमत इति शुधिमते च नमः नमस्तीक्ष्णेशवे तीक्ष्णेशवे च तीक्ष्णेशव इति तीक्ष्णशवे च युधिने युधिने च नमः नमः स्वायुधाय स्वायुधाय च स्वायुधायेति सुयुधाय सुधन्वने सुधन्वने च सुधन्वन इति सुधन्वने च नमः नमः श्रुत्याय श्रुत्याय च पथ्याय पथ्याय च काट्याय च नीप्याय नीप्याय च नमः नमः सूत्याय सूत्याय च सरस्याय सरस्याय च नमः नमो नाद्याय नाद्याय च वैशन्ताय वैशन्ताय च नमः ओप्याय च भट्याय अभट्याय च नमः नमो वर्ष्याय वर्ष्याय च वर्ष्याय अवर्ष्याय च नमः नमो मेघ्याय मेघ्याय च विद्युत्याय विद्युत्याय च विद्युत्यायेति विद्युत्याय नमः नम एत्र्याय एत्र्याय च तप्याय आतप्याय च आतप्यायेत्या तप्याय नमः नमो वात्याय वात्याय च रेष्म्याय रेष्म्याय च नमः नमो वास्तप्याय वास्तप्याय च वास्तुपाय वास्तुपाय च वास्तुपायेति वास्तुपाय चेति च नमः सोमाय सोमाय च रुद्राय रुद्राय च नमः नमः ताम्राय ताम्राय चारुणाय अरुणाय च नमः नमः संगाय संगाय च पशुपतये पशुपतये च पशुपतय इति पशुपतये च नमः नमः उग्राय उग्राय च भीमाय भीमाय च नमः नमो अग्रे वधाय अग्रे वधाय च अग्रे वधायेत्यग्रे वधाय
दूरे वधाय च दूरे वधायेति दूरे वधाय च नमः नमो हन्त्रे च हनीयसे च नमः नमो वृक्षेभ्यः हरिकेशेभ्यो नमः हरिकेशेभ्य इति हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च शम्भव इति शम्भवे च मयो भवे च मयो भव इति मयः भवे च नमः शङ्कराय च शङ्करायेति शङ्कराय च मयस्कराय च मयस्करायेति मयः कराय च नमः शिवाय च शिवतराय च शिवतरायेति शिवाप्तराय च नमः नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च प्रतरणायेति प्रातरणाय चोत्तरणाय उत्तरणायेत्यतोत्तरणाय नमः आधार्यायेत्यार्याय आलाद्याय च आलाद्यायेत्यालाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च प्रवाह्यायेति प्रवाह्याय चेति च नम इरण्याय च प्रपथ्याय च प्रपथ्यायेति प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमः नमो गोष्ठ्याय च गोष्ठ्यायेति गोष्ठ्याय गृह्याय च नमः नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च गह्वरेष्ठायेति गह्वरेष्ठाय च नमः हृदयाय च तन्वेष्प्याय च निवेष्प्यायेति निवेष्प्याय च नमः पाकुंसव्याय च रडस्याय च नमः शुष्ट्याय च हरित्याय च नमः नमो लोप्याय च उलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च पर्णशद्यायेति पर्णशद्याय च नमः नमोपगुरमाणाय च अपगुरमाणायेत्यपगुरमाणाय चाभिघ्नते च अभिघ्नत इत्यभिघ्नते च नमः आख्युदते च आख्युदत इत्याख्युदते च प्रक्षिदते च प्रक्षिदत इति प्रक्षिदते च नमः नमो वः गिरिकेभ्यो देवानां हृदयेभ्यो नमः नमो विक्षीणकेभ्यो नमः विक्षीणकेभ्य इति विक्षीणकेभ्यः नमो विचिन्वत्येभ्यो नमः विचिन्वत्येभ्य इति विचिन्वत्येभ्यः नम आनिर्हतेभ्यो नमः आनिर्हतेभ्य इत्यानिर्हतेभ्यः नमामि वत्केभ्यः
आमेवत्केभ्य इत्यामेवत्केभ्य द्रावे अन्धसः अन्धसत्पदे पदे दरिद्रद दरिद्रन्नीललोहित नीललोहितेति नीललोहिता येषां पुरुषाणां येषां पशूनां मा भेन्मा मारः रोमो मो एषां मो इति मो येषां किं किञ्चन चनाममत आममदित्याममत याते ते रुद्रशिवा शिवा तनो विश्वाह भेषजी विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नः नो मृडजीवसे जीवस इति जीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय क्षयद्वीरायेति क्षयत् वीराय भरामहे मदिमिति मदिं यथा नः शमसत् असद्विपदे विपदे चतुष्पदे विपद इति विपदे चतुष्पदे विश्वं चतुष्पद इति चतुःपदे विश्वं पुष्टं ग्रामे अनातुरमित्यनातुरम् विडानः नो रुद्रोत उत नः नो मयः क्षयद्वीराय नमसा क्षेद्वीरायेति क्षयद वीराय नमसा विधेमते त इति ते यच्छं योश्च च मनुराजते आजते पिता आजत इत्यायजे पिता तदश्याम तव रुद्रप्रणीतौ प्रणीता विप्रणीतौ मानः नो महान्तमुता उतमा मानः नो अर्भकम् मानः उक्षन्तमुत उतमा मानः नो उक्षिदमित्युक्षिदम् मानः नो वधेः पितरं मोता उत मातरं प्रिया मानः तनुवः तनुवो रुद्ररेरिषः रीरिष इति रीरिषः मानः नस्तोके तोके तनये मानः न आयुषि मानः नो गोषुमा मानः नो अश्वेषु रीरिषः रीरिष इति रीरिषः वीरान्मा मानः नो रुद्रभामितः भामितो वधेरविष्मन्तः अविष्मन्तो नमसा विधेमते त इति ते आराते ते गोघ्न उत गोघ्न इति गोघ्ने उत पूरुषघ्ने क्षयद्वीराय पूरुषघ्न इति पूरुषाग्ने क्षयद्वीरायेति क्षयत वीराय सुम्नमस्मे अस्मे ते अस्मे इत्यस्मे ते अस्तु अस्मित्यस्तु रक्षा च नः नो अधि च देवब्रूहि ब्रूह्यथा अथा च नः न शर्म यच्छद्विबर्हाः इति द्विबर्हाः स्तुः श्रुतं गर्तसदं युवानमिति गर्तसदं युवानं मृगन्न भीममुपहत्नुमुग्रमित्युग्रं रुद्रे रुद्रस्तवानः
तवानो अन्यम् अन्यन्ते ते अस्मद् अस्मन्ने निवपन्तु वपन्तु सेनाः सेना इति सेनाः परिणः नो रुद्रस्य हेतिः हेतिर्वृणक्तु वृणक्तु परिद्वेषस्य द्वेषस्य दुर्मतिः दुर्मतिरघायोः दुर्मतिरिति दुःमतिः अघायोरित्यघायोः अवस्थिरा स्थिरा मघवद्भ्यः मघवद्भ्यस्तनुष्व मघवद्भ्य इति मघवद्भ्यः तनुष्वमेढ्यः मेढ्यस्तोकाय तोकाय तनयाय तनयाय मृडयाय मृडयेत मृडया मेढट्टमशिवतम मेढट्टमेत मेढो तम शिवतम शिवः शिवतमेति शिवतम शिवो नः नः सुमनाः सुमना भव सुमना इति सुमनाः भवेति भव परमे वृक्षे वृक्ष आयुधम् आयुधं निधाय कृत्तिम् निधायेति निधाय कृत्तिम् वसानः वसान आचर चन पिनाकम् बिभ्रद बिभ्रदा आगहे कहेति कहे विकिरित विलोहिता विकिरितेति विकिरिता विलोहित नमः विलोहितेति विलोहिता नमस्ते ते अस्तु अस्तु भगवः भगव इति भगवः इति कण्ठा इति श्रुते कण्ठाः दिवकं रुद्राः रुद्रा उपष्ठिताः उपश्रिता इत्युपश्रिताः ये वृक्षेषु तत्पिञ्जराः तत्पिञ्जरा नीलग्रीवाः नीलग्रीवा विलोहिताः नीलग्रीवा इति नीलग्रीवाः विलोहिता इति विलोहिताः ये भूतानामधिपतयः अधिपतयो विशिखासः अधिपतय इत्यधिपतयः विशिखासः कपर्दिनः विशिखास इति विशिखासः कपर्दिन इति कपर्दिनः ते अन्येषु विविध्यन्ति पात्रेषु विविध्यन्ति इति विविध्यन्ति पात्रेषु पिबतो जनानिति जनान् ये पथां पथिरक्षय ऐलभृताः पथिरक्षय इति पथिरक्षयः ऐलभृता यव्युधः यव्युध इति ये तीर्थानि प्रचरन्ति सृगावन्तः प्रचरन्तीति प्राचरन्ति सृगावन्तो न शङ्गिणः सृगावन्त इति सृगावन्तः निसङ्गिण इति निसङ्गिनः य एतावन्तः एतावन्तश्च भूयाकुन्तः भूयाकुन्तश्च तदिशः दिशो रुद्राः रुद्रा विदस्थिरे विदस्थिर इति विदस्थिरे तेषागुं सहस्रयोजने वा सहस्रयोजन इति सहस्रयोजने धन्वानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि